शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च
लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः
नाचाविघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं, मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं शतभिर्मासे वित्फलं लभेत्। संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकं, भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम्, नवमं फलचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननम्, द्वादशेतानि नामानि त्रिसन्ध्यं यः पठेत् नरः, नाचाविघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं, मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं शतभिर्मासे वित्फलं लभेत्। संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकं, भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्,
षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाचा विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम् शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाचा विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्
विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाचा विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाचा विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा
गणेशाय प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकं भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम्, नवमं फलचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननम्, द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः, नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं, मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं शद्भिर्मासे वित्फलं लभेत्, संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकं भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम्, नवमं फलचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननम्, द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः, नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्।
विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम् शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठेत् नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम् शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं
सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाचा विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रम् शतभिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाचा विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रम् शतभिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्।
गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाचा विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं शतभिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तो गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाचा विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं शतभिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य
भवेत् सर्वा गणेशाय प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। शिरसा देवं गौरीपुत्रं विनायकम् भक्तवासं स्मरे नित्य मयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र दूर्मवर्णं तदाष्टमम् नवमं फलचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः नाच विघ्नभयं तस्य सर्वसिद्धिकरं ध्रुवम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रम् षड्भिर्मासे वित्फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टनं ब्राह्मणं च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशाय प्रसादतः। इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्।